सप्रथासिरव आग्नेत्रातः देताकावाये आहय त्वां विप्रासमेधाः नादे देवाः आहय आविवादाः देवाः त्वन्त्वामे इत्सप्राथायादाय आसे आग्नेत्रातः देताकावाये काभिः त्वां विप्रासमेधाः नादे देव दाहैव आविवादाः दिवेधासाः वोयेका आनाग्नेवयो वृद्धं ये पायायं पाकाशांसायां स्वाचनवमाते वरस्पृहां सुनायितायेधाय यशस्ताराम् भजेता यो विश्वादाय देवदो भवतामान्द्राः जनानां माधनापाः प्रप्रथमान्यस्मै प्रास्तामाया नाय यो विश्वादयते वसुहव होतामान्द्राः जनानां माधनापाः प्रप्रथमान्यस्मै प्रास्तामाया नाय यो विश्वादयते वस्वहाय मन्द्रजनानां माधनापात्राप्रथ महानायस्मै वहाये प्रस्तामाया नाय यो विश्वादयते वसाय होतामन्द्रजनानां माधनापात्राप्रथमान्यस्मै प्रास्तामाय त्वग्नाय इडापाः वोजेनावो भिन्नामसा वोजनपा सामाहुवे प्रायञ्च दिष्टमरजम् सुवाध्वाराम्
मामृतम् इराभाः वो येनावग्निर्नमसा वो जानपा तामाहुवे प्रायञ्च तिष्ठमरजम् सुवाद्वाराम् विश्वाद्यादो तामामृतम् इडाभाः वो येनावग्निमे नामसा वो जानपातमाहुवे प्रायाम् चारितिष्ठम् आराध्यम् सुवाद्वाराम् विश्वाद्यादो तामामृतम् इडाभाः वो येनावग्निर्नामसो यो नपो तामाहुवे प्रायाम् चारितिष्ठमराते स्वध्वरम् विश्वस्यादो तामामृतम् इडाभाः वो शेषवनायुमातृषो आन्त्वामत्तारः विन्धाताय आतन्द्राहव्यं वाह साय आवेष्टाः आदित्यवाय राजाय वो अदर्शिगातु वित्तमाये यास्मिन् व्रतानि यादाधुः वो पशुजाः हाय तामारेहस्य वर्धनम् अग्नायिन्नकाः तुनोगेरः इडाभाः वो अग्निरुक्ताय पूर्वायिनः ग्राहवाणव हेलाद्वाराय देशाय विमलतो ब्रह्माणास्पाताय रायवा आवाः भारावानाय अग्निरक्षाय पुरवावः गिरा ग्रावाणव हेरवावः ऋचौ यामिमृतो ब्रह्माणास्पाताय रायवा आवाः वरवानाय अग्निमे विश्वावः आवद गाथाभिष्ये असोदायिणाम् अग्नेनाय गुरुमायिणा श्रोतन्नर अग्नेस्वाजे छायायिच्छा दर्शाया श्रोजे
तन्नव नेमाये देवैरग्ने दयावाभे आसेदजुमरे मित्रार्यामा प्रातर्यावा भायिरा औहवा ये द्वारा दैवदासोऽग्ने देवेन्द्र नामज्वना अनुमाता रम्पृथिवीम् देवावृताय तस्थौणागा स्यासान्मुने इडाभा ये अधज्मा वो भवादायवा बृहतरजानागाधे आया पार्थस्वन्वा गायेरा मम आजातासो हवाः कृता प्रेणा पायमानो त्वाम् यन्माद्रेरा जागन्नापः न दत्ते अग्नेः प्रमृढाय निवार्तानाम् यदोरायिवान् इहा भुवा ये काया माना वानातो यन्मादेरा जागन्नापाः नादता नाय प्रमृढाय निवार्तानाम् तानाम् भुवाय यदोरेसान् इहा भुवाय हित्वामग्नाय मनोर्दाधाय जजना या शाश्वताय दे द्वाय साक मारे ताजाः तव क्षायिताः यन्नमस्याः ताय भवाय नित्वाग्ने मानुर्धते भवाय ज्योतिर्जनाय शश्वते दाये दे मारे तावक्षायिताः यन्नामास्याः ताय ग्रे औहायाः देवादिवेनादाः ओ नामेव श्वासेचम् ओद्वादिन्द्राः त्वामुपवावृणध्वम्
वाजे द्वाजे ववाहते इडाभाः ओ ये प्रयेतो ब्रह्मणस्पदे पादायवेय दोषोन्वृताः अच्छावायम् नर्यम्प वेदाधासाम् देवायाज्ञाम् नाया भूताय ज्येष्ठा देवो न सविता ऊर्ध्ववाजा स्यादानिताः यादाञ्जिबे बागाधे वे वे वायामाय वो ये प्रियोराया हैनिषदाय मत्वायस्ते वासारासते सवेरान्धा ताग्नव सवरङ्गिणम् त्वनासाः प्रापरायिणाम् वो ये प्रावाः यक्ष्वम्बराणाम् वेदान्देवायतायिनाम् अग्नेर्वचभिर्वृणीमाय यांसामायिदान् ययन्धते इडाभाः वो ये अयमग्निस्वेरचः वो आयैरो भागस्य भावाय राययेश स्वभाज्य स्यामाताः भावाय येष त्राथनाम् इडाभाः वो ये त्वामग्ने गृहपताये त्वङ्गातानादराय त्वम्पाता वाये स्वावा रप्रजायिताः यक्षाय्यासेः भावाय चावारायाम् वो ये त्वामग्ने गृहापाते त्वङ्गाता नो अध्वाराय त्वाम्पाता विश्वावारा प्रचेताः यक्षाय यासावा चावार्याम् त्वामाग्ने गृहापाते त्वङ्गाताना अर्थवे त्वाम्बोदा ये वाय वाये स्वावा रप्रजायिताः ये वाय यक्षाय्यासा ये वाय
देवं माता सवताय अपानपाः तंसो भगवाय स्वदं स्वासां सुप्रदादेम् आनेहासां वये आजोता हविरामजयाः भावा निहारं गृहपतिं दधाय भावा वीरास्पदाय नमदाव्यां सापर्याता या जातं पाय वै चित्रयेच्छाय तरुणाः स्यावक्षासः वै नया माता रावनुवाय ये धातवे वै अनाधाया राजे जनात् आधादेता वै भवत्साद्य महितो याञ्चारान् योचरन्माहे चित्राय ये श्रीशास्तारुणस्य वक्षातः शासः येयाव ये नया मातारा वन्वे दिधारवे तावे येयाव ये अनुधाय राजे जनदाधा चीरा चीरा येयाव ये भवत सद्यो माविरोधेयञ्चारन् चारन् येयाव वा ये यतोन वाय येदन्तये कां परः उताये कां ऋतेना ज्योतिषाः संवेशस्व संवेशनाः अनुवे चारुरेहे वाहाय प्रियो देवा नान्यने माहाय जानाय त्राय इमं स्वामा हरिराते तावे दासे हाय आथामेवा सम्माहे माने राया हाय भद्राहे नाः प्रमादेरा याधंगादे हाय भग्राय साख्याय माराय रामा वायन्तवा वाये मूर्धाय नन्दाय वा हरतायं रेषेव्याः वयेश्वानरां प्रेता जातामग्नें कावें सम्राजमतिकायं जानानाम् आसन्नप्पा राञ्जन याः
Agni
यज्ञाये होय हाय आराधताय वृषभरा प्रवीताय होय हाय दिवस्थिता धादुपमाम् गोदानाट होय हाय अपामुपा स महिषा भावद्धा होय वा दे दिवा प्रागे तुना बृहता याव्ये आहार ददाय प्रगभा द्वारवेदे हाय देवा चिदा तादुप मामुदानट हाय आवाम उपा महे स्वावबद्धा ये विवाह नारा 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 दे वीरारण्या हासा च्युताम् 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 जानयत प्राशस्तम् दोराये द्वेषाम् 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 गृहपक्षेमाचव्यम् ये आग्नेयम् नाराः द्वेधते हेरारण्या हास्ता च्युताम् जानयत प्राशस्तम् स्तम् दोराये द्वेषाम् गृहपक्षेमाचव्यम् व्यम् ये अबोधिया नायथामेधा जानाना प्रदायेधेनाम् दिवायादेवुषासम् यक्वायेवा प्रवायामुज्जेहाना प्रभानावाः ससृतेना कामाच इडाभाः भोर्जायन्ताम् महाम्बेपादाम् मोरयमोरम् पुरान् धर्माणाम् नायाम् दङ्गेर्भिः अनाधेयन्ताः आर्यस्मदुर्नवर्मणा आवा धनाद्ये शुक्रन्ते अन्याजतम् तान्याद विरवे अनेभ्यो ये वादे आय स्वाय मायावताय स्वाधावान् भद्राद वो शाणिः राजरस्त इरामग्नाय वृदाः संधानङ्गः शश्वतावन्नवमानाः
यशाधा स्यान्नस्तोनस्तनयः बीजावाः आग्ने साताये सोमाः ते भवतः वा स्माये प्रहतः जाताः मानभवेन् बृहद्मादेगात् आपाम् विवर्ताय ददज्जाधा याय सुदेवायान्द्रेयन्ता पासो निविध ताः याः प्रहता जातः भुवाय मानाभः वायुषद्मासे दतपाम् वेवाताय येह याय सुदेवयान्त्यन्तावदाने येह विधाताय सम्राजाम् असुराः स्याप्राशस्ताम् पुरन्दकृष्टाय महामनो माजेयस्य इन्द्रस्य वावृतव सस्कृतानि वन्दद्वारा वन्दमाना विवाष्टो वेशः अरण्यो नेतायावेदाः गर्भयेव स्वभृतोग विनाये ये जगदेवाधे भावे माधे मनजे येर्या भोजेडा अनादग्नाय प्रणजे यागोधानाम् नत्वा रक्षा ते प्रदनादयज्ञः आनुदः सहमो काङ्कायादा मुक्षत गाय वेयाया